ओम मनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तदेकवारं स्मरामः। गतपाठे विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुशकुन्यश्वबडवपूर्वापराधरोत्तराणाम् इति सूत्रस्य उदाहरणानि अस्माभिः दृष्टानि। ततश्च ग्रन्थानुसारं तत्र सूत्रे पठितानां वृक्षादीनां सप्तानां शब्दानां चारितार्थ्यम् अपि च युगलत्रयं यत् सूत्रे पठितम् अश्वबडव पूर्वापर अधरोत्तर इति युगलत्रयस्य च प्रयोजनम् अस्माभिः विस्तरेण तत्र दृष्टम्। एतत् सूत्रं गतपाठे अस्माभिः सम्पूर्णतया पठितम्। इदानीम् अग्रे सूत्रं पठनीयं वर्तते। तत्र विप्रतिषिद्धं चानधिकरणवाची इदं सूत्रं यद्यपि गतपाठे एव अस्माभिः आरब्धमासीत्, परन्तु गतपाठे अस्य सूत्रस्य केवलं पदच्छेदः कृतः वर्तते। स एव पदच्छेदः अत्र पुनः उच्यते। पुनः उक्त्वा वयम् अग्रे प्रविशामः। इत्येवं द्वन्द्वसमासस्य 12 पाठः अस्माकं गतपाठः आसीत्। 13 पाठस्य अधुना आरम्भः। विप्रतिषिद्धं चानधिकरणवाची। द्वन्द्वे एकवद्भावव्यवस्थायाः एव इदम् अन्यत् सूत्रम्, अग्रिमं सूत्रम्। इतः पूर्वं द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः आरभ्य तावत्पर्यन्तम् अस्माभिः द्वन्द्वे एकवद्भावविशेषः पठितः। द्विगुरेकवचनम् इति तु द्विगौ एकवद्भावस्य विशेषः स तु अस्माभिः तत्पुरुषे एव पठितः। कुतः? यतः द्विगुः इति तत्पुरुषभेदः। भवतु तर्हि विप्रतिषिद्धं प्रथमान्तं पदं च इति अव्ययपदम्, अधिकरणवाचि इति प्रथमान्तं पदम्। तत्र अधिकरणं वक्ति इति अधिकरणवाचि उपपदसमासः भवति। ततः न अधिकरणवाचि अनधिकरणवाचि इति इत्येष विग्रहः अस्माभिः गतपाठे चर्चितः। तत्र विभाषा न विभाषा वृक्षमृगतृणधान्य इत्यादि सूत्रात् विभाषा इति अनुवर्तते। द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः द्वन्द्वः, द्विगुरेकवचनम् इत्यतः एकवचनम् अनुवर्तते। इदानीं व्याख्यातारम् अनुसरन्तः सूत्रस्य अर्थं पश्यामः। किं कथयति व्याख्याता? विप्रतिषिद्धं च अग्रे विभाषा इत्यनुवर्तते इति उक्तमेव। ततः विप्रतिषेधः विरोधः, विप्रतिषेधविषये कथयति। विप्रतिषेध इति शब्दस्य अर्थं कथयति। एवं खलु? यद्यपि विप्रतिषेधे परं कार्यम् इति सूत्रम् अस्माभिः सन्धिप्रकरणे मनोरथः इति प्रयोगसाधनवेलायां पठितम् आसीत्। अतः वयं विप्रतिषेधशब्दस्य अर्थमपि जानीमः। भवतु तर्हि कथयति विप्रतिषेधो नाम विरोधः। कीदृशः विरोधः इत्येतत् अग्रे कथयति। सहानवस्थानलक्षणः, सः अनवस्थानलक्षणः। सः नाम सहैव, न अवस्थानम् अनवस्थानम्, अनवस्थानं लक्षणं यस्य सः अनवस्थानलक्षणः। नाम एकत्र स्थातुं न शक्यते। यदा काभ्याञ्चिद्वाभ्याम् एकत्रैव प्रवृत्तौ सत्यां तेषाम् एकत्र स्थितौ
काचिदापत्तिः विपत्तिः वा भवति, अनिष्टता वा काचित् भवति। अतः तादृशः भवति विरोधः सहानवस्थानलक्षणः, स एव च विप्रतिषेधः इत्युच्यते। एवमेव वयं पश्यामः सर्वत्रापि यत्र द्वयोः सूत्रयोः मिथः विरोधः भवति तत्र वयम् एकस्य तत्र बलीयस्त्वं प्रतिपाद्य, शास्त्रव्यवस्थानुसारं बलीयस्त्वं प्रतिपाद्य एकस्य एव तत्र कार्यं कुर्मः, अपरस्य कार्यं तत्र न भवति। भवतु अधिकरणवाची इति पदम् उक्तम्, अनधिकरणवाची इति पदम् अस्ति। तत्र न अधिकरणम् अधिकरणम् अथवा न अधिकरणवाची अनधिकरणवाची इति अस्माभिः विगृहीतम्। तत्र अधिकरणं नाम किम् इत्युच्यते। तत्र कथयति अग्रे किम् अधिकरणं द्रव्यम्। अधिकरणं नाम अत्र द्रव्यत्वेन ग्राह्यम्। समीचीनम्। द्रव्यविषये च अस्माभिः पूर्वमपि चर्चाः कृताः वर्तन्ते। तत्र जातिरप्राणिनाम् इति सूत्रपठनसमये द्रव्यजातीयाः, गुणजातीयाः, क्रियाजातीयाः शब्दाः अस्माभिः चर्चिताः। एवमेव गतेषु प्रकरणेषु अपि कारके वा स्त्रीप्रत्ययप्रकरणे वा जातिगुणक्रियाशब्दानां तत्र भेदविषयिणी चर्चा अस्माभिः असकृत्कृता वर्तते। भवतु तर्हि प्रकृते अपि अधिकरणशब्देन नाम व्याकरणशास्त्रीयं पारिभाषिकम् अधिकरणं यत् आधारोऽधिकरणम् इत्यनेन प्रतिपाद्यते तदिह न गृह्यते। इह तु अधिकरणशब्दस्य भिन्न एव अर्थः द्रव्यम् इति अर्थः। कुतः द्रव्यार्थ एव, कुतः आधारार्थः न इति चेत् व्याख्यानात्। व्याख्यानं कथं क्रियते इति चेत् लक्ष्यं दृष्ट्वा आचार्यस्य च व्यवहारं दृष्ट्वा व्याख्यानं क्रियते। आचार्यस्य नाम सूत्रकारस्य, शास्त्रस्य प्रणेतुर्व्यवहारं दृष्ट्वा तादृशं व्याख्यानं कुर्मः। प्रकृते च प्रसङ्गम् अवगत्य, उदाहरणानि च अवगत्य इतोपि अस्माकं स्पष्टता भविष्यति। अधिकरणम् इत्यस्य प्रकृते द्रव्यमित्येव अर्थः कुतः स्वीक्रियते। भवतु सद्यः अधिकरणं नाम द्रव्यम् इति। तत्र अग्रे कथयति अद्रव्यवाची विरुद्धार्थकञ्च सूत्रार्थस्य नाम अभिप्रायः कः, सूत्रस्य अभिप्रायः कः, सूत्रगतपदानाम् अभिप्रायः कः, तम् अभिप्रायं सरलीकृत्य वदति व्याख्याता। किं कथयति अद्रव्यवाची विरुद्धार्थकञ्च यत् अद्रव्यवाची अपेक्षितं पुनश्च विरुद्धार्थकम् अपि अपेक्षितं। नाम तत्र विप्रतिषिद्धम् इत्यनेन विरुद्धार्थकत्वं प्रकृते विवक्षितं वर्तते। नाम शब्दद्वयस्यापि अथवा समस्यमानस्य पदस्य अनेकस्य तत्र मिथः विरुद्धार्थकत्वम् अपेक्षितम्। अतः किं कथयति अद्रव्यवाची विरुद्धार्थकञ्च यत् अनेकं सुबन्तम्। अनेकमन्यपदार्थ इत्यतः अनेकम् इत्यपि अनुवर्तते। यद् अनेकं सुबन्तं तदवयवकः द्वन्द्वः। समीचीनम्। नाम तदवयवकः द्वन्द्वः नाम तादृशः द्वन्द्वः यस्य द्वन्द्वस्य सुबन्तानि तादृशानि वर्तन्ते येषां सुबन्तानां मूलशब्दाः तत्र अद्रव्यवाचकत्वं भजेयुः। यतः सूत्रे प्रतिषेधः अपेक्षितः, सूत्रे प्रतिषेधः उक्तः अस्ति न अधिकरणवाचिना न अधिकरणवाची, अर्थात् तत्र न द्रव्यवाची अथवा अद्रव्यवाची एव अत्र अपेक्षितं किम् अनेकं सुबन्तम् अथवा अनेकं सुबन्तं यत् द्वन्द्वस्य वर्तते तत्र विद्यमानाः ये प्रयुज्यन्ते शब्दाः ते शब्दाः द्रव्यवाचकाः नापेक्षिताः। समीचीनम्। अतः तत्र कथयति तादृशः न तदवयवकः द्वन्द्वः विभाषा एकवद्भावकः इत्यर्थः। नाम विकल्पेन तस्य एकवद्भावः भवति इति। फलितमाह नाम कः सूत्रार्थः प्रकृते भवति इति कथयति। किं कथयति चेत् विरुद्धार्थानाम् इति सूत्रार्थं पश्यन्तु।
विरुद्धार्थानाम् अद्रव्यवाचिनां द्वन्द्वः एकवद् वा स्यात् इति। नाम अद्रव्यवाचिनः शब्दाः अथवा अद्रव्यवाचीनि पदानि येषु विरुद्धार्थः भवति, येषाम् अर्थः विरुद्धः भवति। तथा द्वन्द्वे प्रथमस्य यः अर्थः वर्तते, प्रथमस्य पदस्य यः अर्थः वर्तते, तद्विरुद्धः अर्थः द्वितीयस्य अपि पदस्य अपेक्षितः, तदा एषा व्यवस्था। वृद्धार्थानां मूले पश्यन्तु, वृद्धार्थानाम् अद्रव्यवाचिनां द्वन्द्वः एकवद् वा स्यात्। तत्र विभाषा इति पदम् अनुवर्तते, अतः तस्मात् वा इति अर्थः अवगतः भवति। एवं किल? हा, तत्र उदाहरणं व्याख्यात्रा यद्दीयमानमस्ति अग्रे, तदुदाहरणं मूले प्रदत्त उदाहरणात् भिन्नं वर्तते। व्याख्यातुः एव आदौ उदाहरणं पश्यामः, ततः मूले विद्यमानम् उदाहरणमपि द्रक्ष्यामः। व्याख्याता उदाहरणं प्रस्तौति, गोत्वाश्वत्वं गोत्वाश्वत्वे। तत्र गोत्वाश्वत्वं कथं विग्रहः? गौश्च गोत्वञ्च अश्वत्वञ्च एवं विग्रहः। लौकिक विग्रह गोत्वसु अश्वत्वसु, चार्थे द्वन्द्वः इत्यनेन समासः, प्रातिपदिकसंज्ञा सुबुलुक्। किमायातं? गोत्व अश्वत्वं, गोत्व अश्वत्व अनयोः सवर्णदीर्घः भवति, गोत्वाश्वत्व इति लभ्यते। गोत्वाश्वत्व इत्यवस्थायां तत्र विप्रतिषिद्धञ्जानधिकरणवाची इत्यनेन सूत्रेण विकल्पेन अत्र एकवद्भावः क्रियते। नाम एकस्मिन् पक्षे एकवद्भावः भवति, अपरस्मिन् पक्षे एकवद्भावः न भवति। एकवद्भावः यत्र भवति तत्र एकवचनस्था एव विभक्तिः आगच्छति, सु इति। तस्य स्थाने अमि पूर्वः पूर्वरूपं गोत्वाश्वत्वम् इति प्रयोगः सिद्धः भवति। पक्षे अयम् एकवद्भावः विकल्पेन इति कृत्वा पक्षे इतरेतरयोगद्वन्द्वः अपि भवति। गोत्वाश्वत्वे, गोत्वाश्वत्वे इति नपुंसकलिङ्गे भवति। त्वप्रत्ययान्ताः शब्दाः सर्वदापि नपुंसकलिङ्गे भवन्ति इति तत्र लिङ्गानुशासनस्य नियमविशेषः अस्माभिः पूर्वं पठितः वर्तते। समासप्रकरणेषु एव क्वचित् आगतः आसीत् सः नियमः इति अहं स्मरामि। भवतु, तर्हि अत्र पश्यन्तु, अत्र ययोः समासः कृतः, ययोः पदयोः समासः कृतः, गोत्वम् अश्वत्वञ्च, ते पदे अधिकरणवाचीनि स्तः, अधिकरणवाचीनी स्तः। द्विवचने अधिकरणवाचिनी, बहुवचने अधिकरणवाचीनि, वस्तुनि वस्तूनि, एवं रीत्या रूपं मया उक्तं। भवतु, अर्थात् अद्रव्यवाचकत्वम् अनयोः वर्तते, द्रव्यवाचकत्वं नास्ति। गोत्वं तु तत्र जातिः भवति, एवमेव अश्वत्वम् इत्यपि जातिः भवति। द्रव्यत्वं गोत्वस्य नास्ति, न च अश्वत्वस्य अस्ति। अतः अद्रव्यवाचकत्वात् प्रकृते विकल्पेन एकवद्भावः भवति इत्युच्यते। एवमेव अन्यदुदाहरणं व्याख्यात्र प्रस्तूयते। सुखदुःखं सुखदुःखे अग्रे कथयति इत्याद्युदाहरणम्। सुखम् एवमेव दुःखम्, एतद्विषयद्वयमपि अस्माकं द्रव्येषु नान्तर्भवति। अद्रव्यवाचकत्वम् अनयोः शब्दयोः वर्तते। अतः अद्रव्यवाचकत्वादेव अत्रापि विकल्पेन एकवद्भावः भवति। यत्र तु एकवद्भावः भवति तत्र सुखदुःखम् इति भवति, यत्र एकवद्भावः न भवति तत्र इतरेतरयोगद्वन्द्वः भवति। सुखदुःखे इति उदाहरणं प्रयुज्यते। किञ्च
विप्रतिषिद्धत्वम् अपि अनयोः वर्तते। गतमुदाहरणं यत् दृष्टं भवद्भिः, गोत्वं, गोत्वस्य विरुद्धम् अश्वत्वं भवति, अनयोः विरोधः। नाम समानता नास्ति। पूर्वमुक्तं खलु, सहानवस्थानलक्षणः प्रतिषेधः भवति, विरोधः भवति। एवमेव सुखदुःखं, साक्षात् सुखम् इत्यस्य विपरीतं भवति दुःखम्। अतः सूत्रस्य यद्यदपेक्षितं तत्तत् सर्वमत्र अस्ति। अतः एतदुदाहरणद्वयं व्याख्यात्रा प्रस्तुतम्। इदानीं मूलकारेण यदुदाहरणं दत्तं तत्र दृष्टिं कुर्मः। तेन उदाहरणं दत्तं किम्? शीतोष्णं, शीतोष्णे। सामान्येन शीतम् इति वदामः, तस्य विशेष्यत्वेन पदान्तरप्रयोगः न क्रियते यदा अस्माभिः। शीतं हिमम् अथवा उष्णं जलम् इति न वदामः, केवलं वदामः शीतम् अथवा उष्णम्। तर्हि तत्र विशेष्यपदनिवेशाभावे अनयोः द्वयोः अपि पदयोः द्रव्यवाचकत्वं न भवति। यदि कस्यचित् द्रव्यस्य विशेषणत्वेन एतौ द्वौ शब्दौ प्रयुज्येते तदा द्रव्यवाचकत्वं सम्भवति। परन्तु यदा द्रव्यविशेषविवक्षा नास्ति, सामान्यनपुंसकतया विवक्षा वर्तते, सामान्यतया तत्र प्रयोगः क्रियमाणः वर्तते। विशेष्यरहितः प्रयोगः यदि क्रियमाणः वर्तते शीतशब्दमादाय उष्णशब्दं च आदाय, तदा अनयोः द्रव्यवाचकत्वं नास्ति। अपि च मिथः विप्रतिषिद्धत्वमपि वर्तते, विरुद्धधर्मः उभयोः वर्तते। शीतधर्मस्य साक्षात् विरुद्धधर्मः उष्णधर्मः भवति। अतः प्रकृते अपि विकल्पेन तत्र एकवद्भावः भवति। केन? विप्रतिषिद्धं च अनधिकरणवाचि इत्यनेन। कुतः? अद्रव्यवाचकत्वात्। अतः शीतोष्णम् इति समाहारद्वन्द्वे प्रयोगः भवति, शीतोष्णे इति इतरेतरयोगपक्षे उदाहरणं भवति। समीचीनम्। इति एतावान् विचारः सूत्रस्य उदाहरणं यावत्। इदानीम् अग्रे अत्र कश्चन विचारः, कश्चन सिद्धान्तः अस्ति कथ्यमानः। तस्य सिद्धान्तस्य पूर्वपक्षः आदौ अस्माभिः बुद्धौ स्थापनीयः। मूलग्रन्थस्य अग्रिमायाः पङ्क्तेः अवगमनाय अवतरणिका इत्थम् उपनिबध्यमाना वर्तते व्याख्यात्रा। किं कथयन्नस्ति पश्यन्तु। ननु चार्थे इति, चार्थे अर्थात् चार्थे द्वन्द्वः इति इतरेतरयोगसमाहाराभ्याम् एव अत्र एकत्वविकल्पसिद्धेः इदं व्यर्थम्। एवं किल? चार्थे द्वन्द्वः इत्यनेन चतुर्धाः चार्थाः उक्ताः, तत्रापि द्वयोः चार्थयोः द्वन्द्वः भवति इति अस्माभिः पूर्वं विस्तरेण पठितम्। इतरेतरयोगाख्ये चार्थे अपि च समाहाराख्ये चार्थे तत्र द्वन्द्वसमासः भवति इति। अतः एकेनैव सूत्रेण तत्र समास द्वन्द्वभेदद्वयस्यापि प्रवर्तनं क्रियते। समाहारोऽपि विधीयते, इतरेतरयोगोऽपि विधीयते। अतः तदेव अत्र कथयन्नस्ति। ननु चार्थे द्वन्द्वः इति इतरेतरयोगसमाहाराभ्याम् एव अत्र एकत्वविकल्पसिद्धेः इदं व्यर्थम्। समाहारः यत्र करिष्यते, समाहारः तु सर्वदा भवत्येव एकत्वे एव। समूहः नाम एकत्वमेव भजते खलु। पक्षे इतरेतरयोगद्वन्द्वे तु तत्र शीतोष्णे इत्यादीनि रूपाणि लप्स्यन्तेव। तेनैव समाहारद्वन्द्वपक्षे तत्र नपुंसकत्वादिविधानेन शीतोष्णम् इत्यादीनि रूपाणि अपि लप्स्यन्ते। अतः इदं सूत्रं व्यर्थं, नापेक्षितम् इति आक्षिप्यते पूर्वपक्षिणा। पुनश्च कश्चन इतोपि तस्य आक्षेपः, सः स्वीयम् आक्षेपं दृढीकुर्वन् अग्रे पुनः कथयति किम्? न च जातिरप्राणिनाम् इति नित्यं प्राप्ते विकल्पार्थमिति वाच्यम्। जातिरप्राणिनाम् इत्यनेन इति नित्यं विकल्पे प्राप्ते, सः विकल्पः अत्र नित्यतया प्राप्नोति। अतः
प्रकृते विकल्पार्थम अस्य विधेः चारितार्थ्यम अथवा प्रयोजनम अवगन्तव्यम इत्यमेव वक्तव्यम् इति कथयन् अस्ति। कुतः इत्येतत् कथयति अग्रे। जाति प्रवृत्ति निमित्तक द्रव्यवाचिनां द्वन्द्वे एव तत्प्रवृत्तेः इत्यतः समाधानमग्रे कथयिष्यति। परन्तु जातिरप्राणिनाम् इति सूत्रे अस्माभिः सूक्ष्मतया विस्तरेण च पठितं यद् द्रव्यजातीयानां शब्दानां सन्दर्भे एव तेन एकवद्भावः क्रियते। अत्र तु किमुच्यमानं वर्तते? अद्रव्यवाचकानाम् इत्युच्यमानं वर्तते। अतः तस्यापि प्रवृत्तिः नास्ति, तस्य नित्यतया प्रकृते प्रवृत्तिः अस्ति। अतः नित्यतया तस्य प्राप्तौ सत्यां विकल्पार्थम् अयम् आरम्भः कर्तव्यः इत्यपि न वक्तव्यम् इति स्वकीयः पक्षः पूर्वपक्षिणा दृढतया स्थापयितुं यत्तं। परन्तु तस्य अत्र समाधानम् उच्यते। किमुच्यते चेत् अग्रे पश्यन्तु। तर्हि एषः पूर्वपक्षः सम्यक् बुद्धौ स्थापनीयः, तदा अग्रिमः विषयः, अग्रिमा पङ्क्तिः या वर्तते ग्रन्थस्य सा स्पष्टतां याति। किं कथयति? वैकल्पिकः समाहारः, व्याख्याता कथयति वैकल्पिक इत्यादि नियमार्थम् इदम् इत्यन्तम्, अर्थात् वैकल्पिक इत्यतः आरभ्य नियमार्थम् एतावत् पर्यन्तम् समाधानम् उक्तम्। पश्यन्तु उपरि किम् वैकल्पिकः समाहारः। मूले पश्यन्तु, वैकल्पिकः समाहारद्वन्द्वः चार्थे द्वन्द्वः इति सूत्रेण प्राप्तः सः विरुद्धार्थानां यदि भवति तर्हि अद्रव्यवाचिनाम् एव इति नियमार्थम् इदं सूत्रम् आरब्धं वर्तते इत्यर्थः। समीचीनम् अवगम्यते? कः अभिप्रायः? वैकल्पिकः समाहारद्वन्द्वः चार्थे द्वन्द्वः इत्यनेन सूत्रेण प्रकृते प्राप्यमाणः वर्तते। सः समाहारद्वन्द्वः, वैकल्पिकः समाहारद्वन्द्वः यदि कर्तव्यः, विकल्पेन यदि कर्तव्यः, तर्हि विरुद्धार्थानाम् एव वक्तव्यः। स च किं कथयति? सः विरुद्धार्थानां यदि भवति तर्हि अद्रव्यवाचिनाम् एव भवतु इति नियमार्थम्, न तु द्रव्यवाचिनाम् इति। विकल्पेन समाहारः यदि वक्तव्यः तर्हि विरुद्धार्थानामेव, विरुद्धार्थानां यदि भवति तर्हि अद्रव्यवाचिनाम् एव इति नियमः, न तु द्रव्यवाचिनाम् इति। अतः अद्रव्यवाचिनाम् एव भवतु इति नियमार्थम् इदं सूत्रम् आरब्धं वर्तते इति। तस्य किं फलम्? तेनेति, तेनेति मूले किम् उक्तं? तेन द्रव्य किम् उपरि किम् उक्तं? तेन द्रव्यवाचिनाम् इतरेतरयोगः एव। द्रव्यवाचकानां तु इतरेतरयोगद्वन्द्वः एव भविष्यति, तेषां समाहारः न भविष्यति इति सिद्धान्तः अत्र फलितः भवति इति। अग्रे किं कथयति? उक्त नियमेन इत्यर्थः, नाम एतादृश नियमस्वीकारेण इत्यर्थः अत्र फलति इत्यर्थः। समीचीनम् कथयति। द्रव्यवाचकत्वस्य उदाहरणं ददाति। किम्? शीतोष्णे उदके स्तः। अत्र अस्मिन् उदाहरणे शीतोष्णे इति शब्दे, इति शब्दौ, नाम शीतशब्दः उष्णशब्दश्च द्रव्यवाचित्वं भजते। कुतः? यतः उदकस्य विशेषणरूपत्वम्, उदकस्य विशेषणत्वेन अत्र प्रयुज्यमानौ स्तः एतौ शब्दौ। उदकम् अस्ति, कीदृशम् अस्ति इत्येतत् शीतम् अस्ति, अपि च उदकम् अस्ति, कीदृशम् अस्ति इत्येतत् उष्णम् अस्ति। अतः उदकस्य गुणविशेषः इदानीम् एषः सम्पन्नः इति कृत्वा प्रकृते वस्तुतः शीतं किम्? उदकम् अस्ति, उदकञ्च द्रव्यविशेषं भवति। अतः उदकस्य विशेषणत्वात् द्रव्यवाचकत्वेन एव अत्र शीतम् अपि च उष्णम् इति पदद्वयं गृह्यते। समीचीनम्। तदेव कथयति अत्र विरुद्धार्थकत्वे अपि द्रव्यवाचित्वात् न समाहारद्वन्द्वः इति भावः। प्रकृते विरुद्धार्थकत्वं वर्तते,
तथापि अस्य अद्रव्यवाचकत्वं नास्ति, द्रव्यवाचकत्वम् अस्ति। द्रव्यवाचकत्वात् तत्र समाहारद्वन्द्वः नापेक्षितः, इतरेतरयोगद्वन्द्वः एव अपेक्षितः इति सिद्धान्तः एतत् सूत्रारम्भद्वारा अस्माभिः ज्ञायते। अतः एतादृश द्रव्यवाचकानां विरुद्धार्थानां द्रव्यवाचकानां तत्र इतरेतरयोगः एव भवतु, अद्रव्यवाचकानां तु इतरेतरयोगः न भवतु, समाहारः विकल्पेन समाहारः भवतु इति एतादृशनियमाय एतस्य सूत्रस्य चारितार्थ्यम् अथवा एतस्य सूत्रस्य आरम्भः कृतः वर्तते इत्यर्थः। समीचीनम्। इति तत्र सूत्रस्यास्य प्रयोजनम् अपि ग्रन्थकारेण प्रतिपादितम्। ततः अग्रे उच्यते विप्रतिषिद्धं किं प्रत्युदाहरणाय पृच्छति, प्रत्युदाहरणं प्रस्तौति। नाम सूत्रे यदि विप्रतिषिद्धम् इति पदस्य निवेशः न क्रियते तर्हि किं स्यात्, एवं खलु? तर्हि तत्र उच्यते तर्हि सूत्रं कियत् स्यात्? चानध अधिकरणवाची एतावदेव सूत्रं स्यात्। तर्हि सूत्रार्थः अपि कियान् स्यात्? अद्रव्यवाचिनां द्वन्द्वे एकवद्वा स्यात् इति सूत्रार्थः स्यात्, खलु? अतः प्रत्युदाहरणत्वेन प्रस्तुवन् कथयति नन्दकपाञ्चजन्यौ इति प्रत्युदाहरति। किं कथयति? विष्णोः खड्गः नन्दकः। विष्णोः खड्गस्य नाम किमासीत्? नन्दकः। शङ्खस्तु पाञ्चजन्यः। विष्णोः शङ्खस्य नाम किं? पाञ्चजन्यः। तयोः एकत्र विष्णुं सहावस्थानात् न विरुद्धत्वमिति स्थितिः। समीचीनम्, एवं खलु? विष्णौ एव सहावस्थानत्वं भवति उभयोः। सः अनवस्थानं नास्ति, सः अवस्थानत्वं वर्तते। नाम सः विष्णुना सह अवस्थानम् उभयोः वर्तते। अतः एकस्मिन् एव स्थले उभयोः अनवस्थानं न वर्तते, नाम विप्रतिषिद्धत्वं प्रकृते नास्ति। अतः उभयोः विरुद्धत्वम् अपि नास्ति, एवं खलु? यथा शीतोष्णम् इत्यादिना। शीतोष्णयोः कदापि सहावस्थानत्वं भवितुं नार्हति। सहावस्थानत्वं कदापि भवितुं नार्हति। गोत्वश्वत्वयोः अपि कदापि सहावस्थानत्वं भवितुं नार्हति, एवं खलु? एवं सुखदुःखयोः अपि सहावस्थानत्वम् एकस्मिन्नेव काले भवितुं नार्हति। अतः प्रकृते विप्रतिषिद्धत्वं गम्यते। विप्रतिषिद्धत्वं गम्यते इति कृत्वा केषु उदाहरणेषु? पूर्वम् उक्तेषु उदाहरणेषु। परन्तु प्रकृते तु सहावस्थानत्वं वर्तते, नाम विरुद्धत्वं नास्ति। क्व? नन्दकपाञ्चजन्यौ इत्यत्र। तत्र यदि विप्रतिषिद्धम् इति नोक्तं तर्हि अत्रापि समाहारः, अत्रापि विभाषा विकल्पेन एकवद्भावः स्यात्, स तु नापेक्षितः, एवं खलु? अतः तदेव कथयति तयोः एकत्र विष्णौ सहानवस्थानात् न विरुद्धत्वम् इति स्थितिः। अग्रे कथयति इह विप्रतिषिद्धग्रहणाभावे, विप्रतिषिद्धग्रहणं यदि सूत्रेण कृतं तर्हि चार्थे द्वन्द्वः इति समाहारद्वन्द्वः अद्रव्यवाचिनाम् एव इति नियमः लभ्येत। समीचीनम्। विप्रतिषिद्धग्रहणमिति न कृतं तर्हि कः सूत्रार्थः लप्स्यते तत् कथयन् अस्ति। समाहारद्वन्द्वः अद्रव्यवाचिनाम् एव इति नियमः भवति स्म। तथा यदि सूत्रार्थः सम्पन्नः, नाम विप्रतिषिद्ध विचारः यदि सूत्रार्थे नास्ति तर्हि किं भविष्यति तद् कथयति अग्रे। एवं सति नन्दपाञ्चजन्यकम् इति पाक्षिकसमाहारद्वन्द्वो न स्यात्। खलु? एवं सति नन्दकपाञ्चजन्यमिति पाक्षिकसमाहारद्वन्द्वः न स्यात्। समाहारद्वन्द्वस्य सर्वस्यापि
अद्रव्यवाचिष्वेव नियमितत्वात् इति। पुनः पुनः एकवारं सकृते एषः विचारः विचारणीयः। किं कथयति? उदाहरणं कुतः, विचारः कुतः आरब्धः? विप्रतिषिद्धं किम् इति, नाम सूत्रे यदि विप्रतिषिद्धम् इति न पठितम् इति तर्हि किं स्यात्? तर्हि नन्दकपाञ्चजन्यौ इति खलु अग्रे उदाह्रियमाणं वर्तते। तर्हि नन्दकपाञ्चजन्यौ इत्यत्र अपि एकवद्भावः भविष्यति इति खलु आपत्तिः प्रकट्यते। उभयोः विप्रतिषिद्धत्वं नास्ति इति अस्माभिः अवगतम्। एतावान् विचारः स्फुटतया अवगतः। ततः कथयति विप्रतिषिद्धग्रहणाभावे, सत्यं विप्रतिषिद्धग्रहणं यदि कृतं तर्हि तु सूत्रार्थः यः भवति तत्र अवधानं कुर्मः। कः सूत्रार्थः भविष्यति? समाहारद्वन्द्वः अद्रव्यवाचिनामेव इति नियमः लभ्येत। तथा चेत् एवं सति नन्दकपाञ्चजन्यम् इति पाक्षिकसमाहारद्वन्द्वः न स्यात्, न वा? समाहारद्वन्द्वः अद्रव्यवाचिनाम् एव स्यात् इति नियमः लप्स्यते। कुतः? तेन नन्दकपाञ्चजन्यमिति पाक्षिकः समाहारद्वन्द्वः कुतः न लभ्येत? यद्यपि नन्दकपाञ्चजन्यमिति प्रयोगः नापेक्षितः, परन्तु यदि विप्रतिषिद्धम् इति पदं सूत्रे न स्यात् खलु, तर्हि कीदृशः अर्थः लब्धः? तदर्थानुसारं कीदृशम् उदाहरणम् अपेक्षितं सा चर्चा अत्र क्रियमाणा वर्तते। तथा चेत् नन्दकपाञ्चजन्यम् इति प्रयोगः, पाक्षिकः प्रयोगः न लभ्येत। कुतः? यतः नन्दकपाञ्चजन्य इति शब्दद्वयमपि अद्रव्यवाचित्वं न भजते, द्रव्यवाचित्वं भजते खलु। कथयति समाहारद्वन्द्वस्य सर्वस्यापि अद्रव्यवाचिष्वेव नियमितत्वात्। नाम समाहारद्वन्द्वः अद्रव्यवाचिषु एव भवति तर्हि। अतः अयं क्लेशः भवति यदि विप्रतिषिद्धम् इति तत्र पदनिवेशः सूत्रे न क्रियेत तर्हि। विप्रतिषिद्धम् इति पदनिवेशः कृतः इति कृत्वा तत्र नन्दकपाञ्चजन्यौ इत्यत्र विप्रतिषिद्धधर्मः, विप्रतिषेधधर्मः मिथः नास्ति इति कृत्वा अत्र एकवद्भावः अपि न भवति इति। समीचीनम्। अग्रे कथयति, किं कथयति? विप्रतिषिद्धम् इत्युक्तौ तु, नाम विप्रतिषिद्धम् इति यदि उक्तिः क्रियते तर्हि तु विरुद्धार्थानां समाहारद्वन्द्वश्चेत् तर्हि अद्रव्यवाचिनामेव इति नियमः लभ्यते। समीचीनम्। यदि विरुद्धार्थानां समाहारद्वन्द्वः वक्तव्यः तर्हि तत्र द्वन्द्वघटितपदानि यानि सन्ति तानि पदानि अद्रव्यवाचित्वं भजेयुः, तदा एव तत्र एकवद्भावः भविष्यति विकल्पेन। समीचीनम्। कथयति नन्दकपाञ्चजन्ययोः च अविरुद्धत्वात् नायं नियमः प्रवर्तते। नन्दकपाञ्चजन्ययौ यौ स्तः तयोः तु विरुद्धत्वं नास्ति, अविरुद्धत्वं तयोः वर्तते। अतः एष नियमः तत्र न प्रवर्तते इति। परन्तु तदेव नन्दकपाञ्चजन्यौ इत्यत्र अविरुद्धत्वं नास्ति, किञ्च अविरुद्धत्वे सति अनयोः द्रव्यवाचकत्वमपि वर्तते खलु। सूत्रेण तु अद्रव्यवाचकत्वमेव विवक्षितं वर्तते, एवं खलु। कथयति ततश्च द्रव्यवाचित्वे अपि, नन्दकपाञ्चजन्यौ इत्येतेषां द्रव्यवाचकत्वम् अस्ति खलु, तत्र अपि चार्थे द्वन्द्वः इति कदाचित् समाहारद्वन्द्वः, कदाचित् इतरेतरयोगद्वन्द्वश्च भवत्येव। तदाह किमाह इह पाक्षिकः समाहारद्वन्द्वो भवत्येव इति मूले उक्तम्। इह पाक्षिकः समाहारद्वन्द्वः भवत्येव क्व नन्दकपाञ्चजन्यौ इत्यत्र। अत्र व्याख्याता किञ्चित् द्राविडप्राणायामं कृत्वा आनीतवान्।
अतः साक्षात् अपि यदि भवन्तः मूले एव चिन्तनं करिष्यन्ति विषयः सरलतया स्पष्टः भवति। व्याख्यात्रा यद्यपि असङ्गतं किमपि न उक्तमस्ति, अत्र सर्वं सङ्गतमेव उक्तं वर्तते। तत्र एकवद्भावविचारपक्षे सूत्रेण नन्दकपाञ्चजन्यौ इति नाम सूत्रेण नन्दकपाञ्चजन्यौ इत्यत्र एकवद्भावः न सिद्ध्यति। कुतः? मिथः विरुद्धत्वं नास्ति इत्येकम्, अपि च कुतः तत्र द्रव्यवाचकत्वमपि अनयोः वर्तते। परन्तु पाक्षिकसमाहारद्वन्द्वः अत्र सम्भवति। केन? चार्थे द्वन्द्वः इत्यनेन, तेन तु सम्भवति। तेन अत्र द्वन्द्वं कर्तुं क्लेशः नास्ति, पाक्षिकं द्वन्द्वं कर्तुं क्लेशः नास्ति। अतः इतरेतरयोगः अपि भवति, नन्दकपाञ्चजन्यौ इत्यपि भवति, अपि च नन्दकपाञ्चजन्यम् इत्यपि भवति। तत्र तु सूत्रेण तु विकल्पेन एकवद्भावः यः उक्तः वर्तते, तत्र कश्चन नियमः प्रतिपादितः, तदर्थं तत्सूत्रं वर्तते। किं? तदेव मध्ये यः नियमः उक्तः, वैकल्पिकः समाहारद्वन्द्वः चार्थे द्वन्द्वः इति सूत्रेण प्राप्तः, सः विरुद्धार्थानां यदि भवति तर्हि अद्रव्यवाचिनामेव इति नियमार्थम्। एवं खलु? अतः तन्नियमार्थं तत्र क्रियते। तेन शीतोष्णके उदके इत्यत्र समाहारद्वन्द्वः इत्यत्र एकवद्भावः न भवति इति नियमार्थम् इदं सूत्रम्। यद्यपि चार्थे द्वन्द्वः इत्यनेनैव सिद्धिः भवति स्म, यथा नन्दकपाञ्चजन्यं नन्दकपाञ्चजन्यौ इत्यत्र जायमाना वर्तते, परन्तु अद्रव्यवाचिनां सन्दर्भे तत्र कश्चन विशिष्टः नियमः विवक्षितः। तस्य नियमस्य कथनाय एतत् सूत्रस्य आरम्भः कृतः वर्तते ग्रन्थकारेण, सूत्रकारेण। अतः किञ्चित् उपस्थित्या बुद्ध्या सूक्ष्मं चिन्तनमत्र अपेक्षितम्, ततः एव एषः विषयः स्फुटतां याति। बहु नाम सकृदनावगम्यते, द्विवारं पठनीयं, पञ्चवारं पठनीयं, दशवारं पठनीयम्, अवधानेन पठनीयं, निश्चयेन अवगतं भवति विषयः। अस्तु, तर्हि एतावान् विचारः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रिमं सूत्रं वर्तते न दधिपय आदीनि इति। न दधिपय आदीनि इति सूत्रे पदच्छेदं पश्यामः। न इति अव्ययपदं वर्तते, दधिपय आदीनि इति प्रथमान्तं पदं वर्तते, प्रथमाविभक्तेः बहुवचनान्तं वर्तते। दधिपय आदि इति नपुंसकलिङ्गस्य शब्दस्य तत्र प्रथमाविभक्तेः बहुवचनान्तम् इदं रूपं भवति। समीचीनम्। विग्रहः द्रष्टव्यः। दधि च पयश्च, दधिपयसी, दधिपयसी आदिनी येषाम्, तानि दधिपय आदीनि। पय इत्यत्र पयस शब्दस्य सकारस्य रुत्वं जातं वर्तते, रुत्वानन्तरं तस्य यत्वं जातं वर्तते, यत्वानन्तरं तस्य शाकल्यलोपः जातः वर्तते, लोपशाकल्यस्य। अतः न दधिपय आदीनि एवमेव पाठः कर्तव्यः। तत्र सवर्णदीर्घं विधाय तु सूत्रं न पठनीयं। न दधिपयादीनि इति तु सूत्रं न पठनीयं। कुतः? यलोपस्य सवर्णदीर्घदृष्टौ असिद्धत्वात् अत्र सवर्णदीर्घः न प्रवर्तते इत्यर्थः। अतः न दधिपय आदीनि इत्येव वक्तव्यम्। बहूनि सन्ति तादृशानि सूत्राणि, यथा अर्ष आदिभ्योच्, तत्रापि अर्षस् इत्यत्र सकारस्य रुत्वं, रु इत्यस्य यत्वं, शाकल्ये लोपः भवति। तदसिद्धत्वात् पुनः तत्रापि सवर्णदीर्घः न भवति। समीचीनं भवतु।
सूत्रस्य अर्थप्रपञ्चं प्रविशामः। करिष्यते, सूत्रार्थः अपि करिष्यते, व्याख्याता अपि बहु किमपि वक्तव्यम् अस्ति तद् वक्ष्यते, परन्तु यथा अस्माकं परिपाटी अस्ति एव, वयं तत्तत् सूत्रे उपस्थितं गणपाठं सकृत पठामः। सूत्रस्य इतोपि स्पष्टतायै एतेन व्याजेन वा गणपाठस्य जीवने एकवारं वा अस्माकं मुखात् पारायणं भवतु, तदर्थं वा। अस्तु, इदानीम् अहं दधिपय आदिगणे ये शब्दाः महर्षिणा पाणिनिना पठिताः तेषां सकृत् पाठं करोमि। ध्यानेन ते शब्दाः श्रोतव्याः, अग्रे सूत्रस्थ विचारे प्रयोजनाय भवन्ति। तत्र एवं शब्दाः वर्तन्ते: दधिपयसि, सर्पिमधुनि, मधुसर्पिषि, ब्रह्म प्रजापति। सर्वत्र अवधानं कुर्वन्तु, प्रथमा विभक्तेः द्विवचनान्तानि एव पदानि पठितानि सन्ति। शिव वैश्रवणवौ, पुनः पठामि, शिव वैश्रवणौ इति। ततः स्कन्दविशाखौ, ततः परिव्राजककौशिकौ, ततः परिव्राटकौशिकौ, ततः प्रवर्ग्योपसदौ, शुक्लकृष्णौ, इद्माबर्हिषि, दीक्षातपसि, श्रद्धातपसि, मेधातपसि, अध्ययनतपसि, उलूखमुसले, पुनः वदामि, उलूखलमुसले, अग्रिमः आद्यवसाने, श्रद्धामेधे, ऋक्सामे, वाङ्मनसे इति दधिपय आदीनि इति। समीचीनम्। तर्हि तत्र इदानीम् अग्रे पश्यामः, अग्रे पठामः। किं कथयति? व्याख्यातारं पश्यन्तु। न दधिपय आदीनि एतानि नैकवत् स्युरिति। अग्रे कथयति: येषां समाहारद्वन्द्वः नास्ति इत्यर्थः। सूत्रे मूले सूत्रार्थः अवलोकनीयः। एतानि नैकवत् स्युः। एतानि कानि? दधिपय आदि गणे पठितानि यानि शब्दस्वरूपाणि तानि एकवत् न भवन्ति, नाम एतेषाम् एकवत् भावः न भवति। अर्थात् शब्दान्तरैः कथयामः यदि येषां समाहारद्वन्द्वः नास्ति, समाहारद्वन्द्व एव एतेषां नास्ति। केषां? दधिपय आदि गणे पठितानां शब्दानां। समीचीनम्। एकवद्भावः एव नास्ति तर्हि समाहारोऽपि कुतः इति उच्यते। समीचीनम्। उदाहरणं दीयते। किम्? प्रथमम् उदाहरणं दधिपयसि। कथं विग्रहः कर्तव्यः? दधि च पयश्च। समीचीनम्। समासः प्रातिपदिकसंज्ञा सुब्लुक्। दधि पयस् इति आयाति। ततः प्रथमा विभक्तेः द्विवचने इतरेतर योगद्वन्द्वः इति कृत्वा द्विवचने औ प्रत्ययः, तस्य स्थाने शी आदेशः, तस्य ई इति अवशिष्यते। दधि पयस् ई मेलनेन दधि पयसी इति प्रथमा विभक्तेः द्विवचनान्तं रूपम् इदं सिद्ध्यति। तत्र कथयति: जातिरप्राणिनाम् इति नित्यम् एकत्वं प्राप्तं बाधित्वा व्यञ्जनद्वन्द्वत्वात् विकल्पः प्राप्तः सोऽपि न भवति। इतः पूर्वं पठितस्य शास्त्रद्वयस्य अत्र प्रवृत्तिः। एकं तु जातिरप्राणिनां, द्रव्यजातीयानाम् एव तत्र द्वन्द्वे एकवद्भावः भवति इति तेन उक्तं किल आसीत्। अतः अत्र दधिशब्दः पयश्शब्दश्च जातिवाचकः वर्तते, द्रव्यजातिवाचकः वर्तते, द्रव्यजातित्वम् अनयोः वर्तते इति कृत्वा द्रव्यजातिवाचकौ एतौ शब्दौ स्तः इति कृत्वा प्रकृते जातिरप्राणिनाम् इत्यनेन नित्यतया एकत्वम् एकवद्भावः प्राप्यमाणः आसीत्। अपि च
विभाषा वृक्ष मृग तृणधान्य व्यंजन इति सूत्रे व्यंजन शब्दोऽपि आगतः। दधि एकं व्यंजनं भवति। पयः इत्यपि व्यंजनवाचकं त्वं भजते। अतः तेन चेत् प्रकृते विकल्पेन एकवद्भावः प्राप्तः इचेत् सोऽपि न भवति। अग्रे कथयति सोऽपि न भवति, नाम एतत् सूत्रारम्भसामर्थ्यात् अथवा एतद् गणपाठसामर्थ्यात् अत्र यः कोऽपि प्राप्तः प्राक्तनेन सूत्रेण क्षन्तव्यः एकवद्भावः सः अत्र न भवति। समीचीनम् इति एकम् उदाहरणम्। अधुनैव मया गणपाठः कृतः, तत्र एकः शब्दः पठितः इद्मा बर्हिषि। तद् एकम् उदाहरणत्वेन प्रस्तुवन् वर्तते। मूले किं कथयति? इद्मा बर्हिषि इति। तत्र इद्मञ्च बर्हिश्च इति विग्रहः क्रियते। इद्मशब्दः नपुंसकलिङ्गे, बर्हिशब्दः बर्हिस् इति सकारान्तशब्दः पुंलिङ्गे भवति इति अमरकोशे उक्तम् अस्ति। भवतु सकारान्तः शब्दः। तर्हि तत्र इद्मञ्च बर्हिश्च सर्वं समासः प्रातिसंज्ञा लुक् इत्यादिकं विधाय इद्म बर्हिस् इति लभ्यते। तथा द्विवचने औ तस्य स्थाने शी ई अवशिष्यते। सकारस्य प्रकृते षत्वं भवति। इद्म बर्हिषि ई, इद्म बर्हिष् ई मेलनेन इद्म बर्हिषि इति भवति। इद्मं नाम काष्ठस्य कृते उच्यते। बर्हिः नाम कोऽर्थः? कुश, कुशविशेषः। कुशस्य नाम नामान्तरं भवति बर्हिः इति। कुशः वा कुशा वा इति। समीचीनम्। कथयति निपातनात् दीर्घः मूले कथयति। क्व? एतावता इद्म बर्हिषि इत्येव सिद्धं वर्तते। इद्मा बर्हिषि इति कथं लब्धं भोः? इद्मा शब्दस्तु इद्म शब्दस्तु स्त्रीलिङ्गे नास्ति, नपुंसकलिङ्गे एव भवति। अतः समासे इद्मा बर्हिषि इति कथं दृश्यते, कथं च श्रूयते? तदर्थं कथयति निपातनात् दीर्घः। नाम एते शब्दाः सर्वेपि तत्र दधिपय आदीनि इति गणे निपातिताः वर्तन्ते। अतः तन्निपातनवशात् तत्र दीर्घः भवति इत्यर्थः। कस्य? इद्म इत्यत्र मकारोत्तरवर्ति अकारस्य। अतः आरूपेण श्रवणं जायते। अतः इद्मा बर्हिषि इति द्विवचनस्थम् एव तत्र वयं रूपं प्राप्नुमः। समीचीनम्। पुनः अग्रे उदाहरणं कथयति किम्? ऋक्सामे इति खलु। तत्र पाठसमये गणपाठसमये सर्वान्ते शब्दद्वयं पठितमासीत् मया, भवन्तः स्मरेयुः। ऋक्सामे वाङ्मनसे तद् उभयमपि अत्र दत्तं। नाम मध्यभागात् किञ्चित् केचन एव शब्दाः, येषु कश्चन विशेषः वर्तते, ते शब्दाः अत्र आनीय प्रदत्ताः उदाहरणत्वेन। सर्वे तु न प्रदत्ताः गौरवात्, सर्वेषु च विशेषाभावात्। कथं विग्रहः ऋक्सामे इत्यस्य? ऋक् च साम च एवं विग्रहः भवति। तत्र शङ्का जायते, कथं ऋक्सामे इति इतरेतर योगे द्विवचने प्रयोगः? ऋक् शब्दः चकारान्तः स्त्रीलिङ्गे अस्तु, अङ्गीकुर्मः। कुत्वात् ककारः जातः, ऋक्साम इति लब्धम्। परन्तु सामशब्दस्तु नकारान्तः खलु। सामसामनि सामानि, कर्मकर्मणि कर्माणि इति वत्। अतः प्रकृते यथा दधिपयसि, इद्मा बर्हिषि इत्यादयः प्रयोगाः यथा उक्ताः द्विवचनान्ताः, तद्वत् कुतः ऋक्सामनि इति नोच्यते? कुतः ऋक्सामे इति उच्यते? सामशब्दस्य तु अकारान्तत्वं नास्ति, पत्रशब्दवत् फलशब्दवत् यत् फले पत्रे इत्यादिवत् अत्र उच्येत। तत्र कथयति किम्? अचतुर इत्यादिना
अच् समासान्तः सूत्रमस्ति पञ्चमाध्यायस्य चतुर्थे पादे एकं दीर्घम् अष्टाध्याय्याः दीर्घतमं सूत्रम् अचतुर विचतुर सुचतुर पुंसधेन वनडु हर्क्साम वाङ्मनसाक्षि वाङ्मनसाक्षि वाङ्मनस अचतुर विचतुर सुचतुर पुंसधेन वनडु हर्क्साम ऋक्साम अपि च वाङ्मनस इति तत्र अनयोः निपातनं क्रियते अच प्रत्यान्ततया निपातनं क्रियते अचतुर विचतुर सुचतुर पुंसधेन वनडु हर्क्साम वाङ्मनसाक्षि भ्रूदारगवोर्वष्ठिव पदष्ठीव नक्तं दिवरात्रिं दिवाहृदिवसरजस निश्चय सपुरुषायुषत्र्या विसर्गजातोक्ष वृद्धोक्ष महोक्ष पशुनगोष्ठ स्वाहा एवं रीत्या एकं दीर्घं सूत्रं वर्तते पठिष्यते अस्माभिः अग्रे भवत्सु येन अष्टाध्यायी कण्ठस्थीकृता वर्तते तेषाम् इदं सूत्रं परिचितमपि स्यात् कण्ठस्थीकृतमपि स्यात् भवतु तर्हि प्रकृते ऋक्सामन् इत्यस्मात् शब्दात् अच् इति समासान्तः प्रत्ययः अचतुर विचतुर इत्यनेन निपात्यते अतः वाङ्मनसे इत्यत्रापि तद्वदेव अतः स्थितिः जायते कथं जायते ऋक्सामन् अ नस्तद्धिते अन् इति टिलोपः भवति ऋक्साम अऋक्साम इदानीम् अकारान्तत्वं शब्दस्य सम्पद्यते पर्वल्लिङ्गं द्वन्द्व तत्पुरुषयोः सामन् शब्दः नपुंसकलिङ्गे अतः नपुंसकलिङ्गत्वमेव तिष्ठति समग्रस्य पदस्य अतः ऋक्सामे इत्युच्यते समीचीनम् एवमेव वाङ्मनसे इत्युच्यते तत्र वाङ्मनस् इति शब्दः लभ्यते ततः अचतुर्विचतुर इत्यादिना सूत्रेण अच् इति समासान्तः टिलोपः भवति टेः अतः वाङ्मन नैव अत्र टिलोपप्राप्तिर्नास्ति टेः इत्यनेन तु डित्पर्गत्वम् अपेक्षितम् अचः डित्पर्गत्वं नास्ति न च नान्तत्वं प्रकृते वर्तते यत् नस्तद्धिते इत्यस्य प्रकृते स्यात् तर्हि किं तर्हि किमपि न वाङ्मनस् इति सकारः तथैव तिष्ठति अस् इति टिः तथैव तिष्ठति तत्र प्रत्ययस्य अच् समासान्तप्रत्ययस्य मेलनं भवति तावदेव वाङ्मनसा इति मनश्शब्दः अपि नपुंसकलिङ्गे इति कृत्वा पर्वल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति आश्रित्य प्रकृते इतरेतरयोगद्वन्द्वे नपुंसकलिङ्गमेव समस्तपदस्य भवति वाङ्मनसे इति व्यवह्रियते इत्यर्थः कथयति अग्रे वाङ्मनसे इति वाक् च मनश्चेति विग्रहः पूर्ववत् समासान्तः नाम अचतुर्विचतुर इत्यनेनैव समासान्तः अच् इति प्रत्ययः विस्तरेण तु तत् सूत्रमस्माभिः अग्रे पठिष्यते तद्धितेषु कथयति एतावान् विचारः मूले उक्तः तु समाप्तः परन्तु तत्र अग्रिम सूत्राणाम् अवगमनाय विशिष्य अग्रे अचिरेण पठिष्यमाणयोः द्वयोः सूत्रयोः अवगमनाय प्रकृते अस्य सूत्रस्य अधुना क्रियमाणस्य विचारस्य स्पष्टता अपेक्षिता एवं खलु तर्हि ध्यानेन शृण्वन्तु किं कथयति अत्र गणे ब्रह्मप्रजापति इत्यादि पठितम् ब्रह्मप्रजापति इत्यादयः शब्दाः पठिताः समाहारद्वन्द्वः एव इति नियमप्रक्रमेऽपि नियमस्य प्रवृत्तौ अपि समाहारद्वन्द्वे एव तत्र समाहारद्वन्द्वः एव इति नियमः अस्माभिः कुत्र प्रतिपादितः द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यत्र प्रतिपादितः कः सः नियमः आसीत् स्मरेयुः भवन्तः चेत् चार्थे द्वन्द्वः इत्यनेन समाहारद्वन्द्वत्वेन एव एकत्वस्य सिद्धे कुतः समाहारः नाम कस्यचित् एकत्वस्य एव पर्यायभूतः अर्थः तेनैव एकत्वे सिद्धे पुनः द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यादिनां कथं कुतः तत्र आरम्भः इति चेत् नाम अत्र एभिः सूत्रैः येषाम् एकवद्भावः उच्यमानः वर्तते तेषां समाहारद्वन्द्वः एव यथा स्यात् इतरेतरयोगद्वन्द्वः यथा न स्यात् इति नियमार्थं सः नियमः मध्ये मध्ये असकृतव्याख्यातरापि स्मारितः मयापि मध्ये मध्ये उक्तं सः नियमः अत्र
जीवात् भूतः वर्तते, बैक्बोन् वत् वर्तते, अतः तं विषयम् अवश्यम् अवगच्छन्तु, अन्यथा अत्र सर्वमपि द्वन्द्वसमासस्य यत् कान्सेप्ट् अस्ति तद् इतस्ततः गच्छति, तद् वयं सम्यक्तया अवधारयितुं न शक्नुमः। भवतु, तं स्मरेयुः भवन्तः इति विश्वसिमि। अग्रे कथयति, पश्यन्तु, अतः तं नियमं बुद्धौ संस्थाप्य अग्रिमं विचारं शृण्वन्तु। कथयति, समाहारद्वन्द्वः एव इति नियमप्रक्रमेऽपि, प्रक्रमो नाम तत् प्रवृत्तावपि, नानेन नियमस्य एव निषेधः, नानेन न अनेन, अनेन केन, न दधिपय आदीनि, न इत्यनेन सूत्रेण नियमस्य एव निषेधः, तस्य नियमस्य एव निषेधः इति न। कुतः? ब्रह्म प्रजापति इत्यादौ नियमस्य अप्राप्तेः, ब्रह्म प्रजापति इत्यादिषु प्रयोगेषु तु नियमस्य प्राप्तिः नास्ति एव भोः। कथं प्राप्तिः नास्ति? यतः इतः पूर्वं केनापि सूत्रेण ब्रह्म, तत्र ब्रह्म च प्रजापतिश्च इत्यत्र एकवद्भावव्यवस्था केनापि न उक्ता। द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इत्यतः आयान्तु पठन्तः भवन्तः, एतावत् पर्यन्तं न केनापि अत्र एकवद्भावः उक्तः वर्तते न वा? अनुवादे चरणानां तेन नोच्यते, अध्वर्युकृतनुपुंसकं तेनपि नोच्यते, अध्ययनतो विप्रकृष्टाख्यानाम् इत्यस्यापि प्रवृत्तिः नास्ति, जातिरप्राणिनां तेन तु अप्राणिनामेव उक्तम्, एते तु प्राणिनः सन्ति, के? ब्रह्मा अपि च प्रजापतिः। क्षुद्रजन्तवः न भवति, येषां च विरोधः शाश्वतिकः, प्रसङ्गः एव नास्ति, शूद्राणाम् अनिर्वसितानां सूत्रां प्रसङ्गः नास्ति, गवाश्वप्रभृतीनि गणे अपि एते न सन्ति। विभाषा वृक्ष मृग तृणधान्य व्यञ्जन पशुपण्यश्वपड़ूर्वाधरा कुत्रापि नास्ति। एवमेव विप्रतिबद्धञ्चानधिकरणवाची सद्येव सूत्रं पठि तत्रापि नास्ति, कस्यापि अत्र प्रवृत्तिः नास्ति, परन्तु केषुचिदेव शब्देषु इत्यपि अवगन्तव्यम्। ब्रह्म प्रजापति इत्यादिषु, न तु दधिपयसि इत्यादिषु, तत्र तु कथं कथं प्रवृत्तिः आसीत् जातिरप्राणिनाम् इत्यस्य, खलु? अपि च कस्य? व्यञ्जनद्वन्द्वत्वं केन कृतमासीत्? द्वन्द्वश्च प्राणिदूरसेनाङ्गानां व्यञ्जनद्वन्द्वत्वम्, अधुनैव खलु मया उक्तम्, उपरि पङ्क्तिः आगता आसीत्, जातिरप्राणिनाम् इति नित्यम् एकत्वं प्राप्तं बाधित्वा, विभाषा वृक्षमृगतृणधान्य व्यञ्जन, तत्र व्यञ्जनशब्दः अपि पठितः। अतः केषुचन शब्देषु तु प्राक्तनः उक्तः नियमः प्राप्यमाणः भवति, तस्य बाधः एतेन क्रियते, नित्यतया द्वित्वमेव भवति, इतरेतरयोगद्वन्द्वः एव भवति, परन्तु ब्रह्मप्रजापति इत्यादीनां प्रयोगाणां विषये अत्र विशेषः उच्यमानः वर्तते। अयं विशेषः अपि अवधारणीयः, यावत् शक्यम् अत्रैव स्पष्टता यत्र प्रयतनीयं, यथा अग्रिमसूत्रे अस्य सिद्धान्तस्य अस्ति काचिदपेक्षा। समीचीनं भवतु। पुनः वदामि, कः विचारः अत्र प्रचलति? अत्र गणे ब्रह्मप्रजापति इत्यादि पठितं समाहारद्वन्द्वः एव इति नियमप्रक्रमेऽपि नानेन नियमस्यैव निषेधः, नाम तस्य निषेधस्य ब्रह्मप्रजापति इत्यादिषु शब्देषु इत्यादिषु इतरेतरयोगघटितपदेषु तस्य नियमस्य अत्र निषेधः नास्ति, यथा उपरि कृतः क्व दधिपयसि इत्यादिषु। कुतः? ब्रह्म प्रजापति इत्यादौ नियमस्य अप्राप्तेः, एतेषु प्रयोगेषु तस्य नियमस्य प्राप्तिरेव नास्ति। कथयति, किन्तु एकत्वस्य, किन्तु एकवत्वस्य एव निषेधः इति अनुषज्यते। निषेधः इत्यस्य अस्माभिः तत्र योजनं कृत्वा वाक्यसम्पूर्तिः कर्तव्या। किन्तु एकवत्वस्य एव निषेधः, तर्हि तद् एकवत्वं केन प्राप्तम् इति चार्थे द्वन्द्वः इत्यनेन प्राप्तम्। कुतः? चार्थे द्वन्द्वः इत्यनेन एकत्वं विधीयते। एकत्वं कुतः लभ्यते? तत्र समाहारत्वेन। कुतः? समाहारस्य एकत्वं स्वतः सिद्धम्, अतः समाहारः नाम एकः एव भवति। कस्यचित् एकस्य पदार्थविशेषस्य अथवा द्रव्यविशेषसमाहारः नाम समूहः नाम एकत्वमेव भजते। समीचीनम्। अतः तत्र तेन प्राप्तस्य एकत्वस्य निषेधः ब्रह्मप्रजापति इत्यादिषु क्रियते। अन्येषु तु
यः नियमः अत्र अस्माभिः द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इत्यतः आरभ्य प्रतिपादितः तस्य अपि बाधः भवति इति कथयति। तथा च अग्रे कथयति तथा च चार्थे द्वन्द्वः इति समाहारद्वन्द्वस्य निषेधः फलति इति। क्वा ब्रह्म प्रजापति इत्यादिषु अन्यत्र अन्यत्रापि तानि तानि रूपाणि अत्र अस्माभिः दधिपय आदि गणस्थानि दृष्टानि द्रष्टव्यानि येषु पूर्वं प्रतिपादितस्य नियमस्य प्राप्तिः अस्ति अथवा चार्थे द्वन्द्वः इत्यनेन सूत्रेण एकवद्भावस्य प्राप्तिः वर्तते। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। श्वः वयम् अधिकरणैतावत्वे च इति सूत्रमादाय अग्रे पठिष्यामः। अग्रे द्वित्रेषु सूत्रेषु मितः सम्बन्धः वर्तते। अचिरेण एव च एतत् सूत्रम् अधिकरणैतावत्वे च अपि च विभाषा समीपे इति सूत्रद्वयं पठित्वा एकवद्भावप्रपञ्चं वयं समापयिष्यामः द्वन्द्वसमासस्थम्। ततः अग्रे अन्याः काश्चन व्यवस्थाः द्वन्द्वविषयिण्यः अत्र प्रकरणे वक्ष्यन्ते। भवतु केचन समासान्तः अपि सन्ति, ते वक्ष्यन्ते अग्रे। अद्यतनपाठः अत्रैव समाप्तिं गच्छति अस्माकम्। एषः 13 पाठः। मङ्गलम्। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।